सायङ्काले वनान्ते कुसुमितसमये सैकते चन्द्रिकायाम् त्रैलोक्याकर्षणाङ्गं सुरनरगणिका मोहनापाङ्गमूर्तिम् सेव्यं शृङ्गारभावैः नवरसभरितैः गोपकन्यासहस्रैः वन्देऽहं रासकेलीरतमतिसुभगम् पश्य गोपालकृष्णम्। श्रीगुरुभ्यो नमः। वन्दे संस्कृतमातरम्। सर्वेभ्यः नमस्काराः। इदानीम् अन्तिम अङ्के स्मः। अन्तिमः अङ्कः तथापि एकैकः अङ्कः अत्यन्त विशिष्टः। अत्र षष्ठाङ्कस्य आरम्भे विष्कम्भकः इट्स् a type of interlude between two ankas, and it's a short scene that connects the story of the drama by briefly explaining to the audience what has occurred in the interval between the two ankas. पूर्वतनाङ्के किञ्चित् अग्रे अस्मिन् अङ्के किम् अभवत् इति किञ्चित् मध्ये तन्मध्ये सेतु इव. And this particular Vishkambaka is a Mishra Vishkambaka, where Kanchukiya speaks Sanskritam, tat Pratihari Prakrita Bhashaya. So where mixture of characters is there, it is called as Mishra Vishkambaka. एतन्मध्ये किम् अभवत् इति पूर्वमेव अत्र किञ्चित् कथयामि. पूर्वं किम् अभवत्, पञ्चमाङ्कस्य अन्ते विदूषकः वदति एषः मगधराजः सिद्धः अस्ति, सैन्यः चतुरङ्गबलेन सह सिद्धः अस्ति. अनन्तरं वत्सदेशप्रजाः अपि सर्वे सोत्साहेन इदानीं युद्धं कर्तुं ते सज्जाः. एवम् इत्युक्ते अग्रे युद्धसन्नद्धः भव इति सूचना उदयनः अपि ततः प्रस्थानं करोति. एतन्मध्ये पञ्चम षष्ठ अङ्कयोः मध्ये युद्धः जातः. उदयनः अपि अति पराक्रमेण युद्धं कृतवान्. सः आरुणिः अतीव बलशाली. यद्यपि सः अतीव बलशाली, एतस्य सैन्यबलेन अनन्तरम् आत्मबलं सर्वस्य अधिकतया तेन सः युद्धं कृत्वा इदानीं सः विजयं प्राप्तवान् अस्ति. तस्मिन् प्रसङ्गे प्रायः सः वत्सदेशं पुनः गतवान् अस्ति. इदानीं पद्मावती मगधदेशे नास्ति. स एतत् सर्वं समाप्य पद्मावतीम् अपि पद्मावती यदा पद्मावती गच्छति तया सह वासवदत्ता गच्छति एव, यतः सा न्यासरूपेण अस्ति. दिस् इस् अवर् असम्प्शन्. तत्र किमपि तथा नास्ति, किन्तु कथा एवं एतत् सर्वम् अस्माभिः एव ऊहा करणीया. तत्र तस्मिन् प्रसङ्गे भविष्यति इति पश्यामः. And Bhasa, he very beautifully he brings end to all the loose ends. इत्युक्ते तत्र नाटकस्य इदानीम् अन्तिमलक्ष्यं फलप्राप्तिः अस्ति. किम् अस्ति तत्, वासवदत्तायाः उदयनेन सह पुनः समागमः. तन्मध्ये राज्यप्राप्तिः तु अभवत्. पुनः कथं सः वासवदत्ताम् उदयनेन सह योजयति इति पश्यामः. ततः प्रविशति काञ्चुकीयः. सः उज्जयिन्या आगतः अस्ति, द चेम्बर्लिन्. काञ्चुकीयः सः प्रविशति. अनन्तरं पृच्छति, कैः भोः काञ्चनतोरणद्वारम् अशून्यं कुरुते. काञ्चनतोरणम् इत्युक्ते तत्र तद् राजभवनं खलु, अतः सर्वत्र स्वर्णस्तम्भाः सन्ति, तोरणमपि स्वर्णं, तत्र
रत्नानि मणिखचितानि तोरणानि सन्ति। काञ्चन तोरणद्वार इत्युक्ते मुख्यद्वार इत्यपि भवति। अशून्यं कुरुते, अशून्यं कुरुते इस् अ ब्यूटिफुल एक्स्प्रेशन। हू इज गार्डिंग दिस ऑलवेज? कदापि एतत् स्थलं त्यक्त्वा न गच्छति इति अशून्यं कुरुते इत्युक्ते हू इज ऑन ड्यूटी तथा। तदा तत्र प्रतिहारी आसीत्। प्रतिहारः इत्युक्ते एव द्वारः। यः तत्र तिष्ठति सा प्रतिहारी। तत् कदाचित् प्रतिहारी इत्यपि भवति, कदाचित् प्रतिहारी इत्यपि भवति। प्रायः व्याकरण रीत्या उभावपि साधु एव। प्रविशति सा आर्या। अहं विजया, किं क्रियताम्? सा पृच्छति किं कार्यमस्ति, किम् इच्छति इति तं पृच्छति। भवती निवेद्यतां निवेद्यतां वत्सराज्य लाभ प्रवृत्तोदयाय उदयनाय। सः वदति काञ्चुक्यः वत्सराज्य लाभ प्रवृद्ध उदयाय उदयनाय किं निवेदनीयं? वत्सराज्यम् इत्युक्ते यं देशं सः पालयति स्म वत्सराजं राज्यं। वत्सराज्य लाभ प्रवृद्धः। इदानीं सः किं वत्सराज्यं पुनः प्राप्तवान् अस्ति। लाभः इत्युक्ते पुनः प्राप्तिः अस्ति, तेन सः वर्धितः। प्रवृद्ध उदयः इत्युक्ते हिस् ग्लोरी हेस् बीन् एन्हान्स्ड्। तादृशस्य उदयनाय, that means it's an adjective for Udayana, who has got back the glory, past glory. Vatsarajya labha pravriddhodayaya udayanaya. Tatrapi udayanaya chaturthi tat visheshanam. तस्मै निवेदय एष खलु महासेनस्य सकाशात् रैभ्यस गोत्रः काञ्चुकीयः प्राप्तः। सो सः वदति काञ्चुकीयः, अस्तु गच्छ, यः राज्यं प्राप्य इदानीम् अत्यन्तसन्तुष्टः अस्ति उदयनः, तं गत्वा एतत् सन्देशं निवेदय महासेनस्य सकाशात्। महासेनः कः? चण्डमहासेनः, वासवदत्तायाः पिता, यः उज्जयिन्याः राजा, अत्यन्तप्रबलः राजा। तस्य सकाशात् सः प्रेषितवान् अस्ति रैभ्यस गोत्रः। ही identifies himself with the clan, the gotra, रैभ्यस गोत्रः. Maybe that was the style of introducing. काञ्चुकीयः प्राप्तः, who has been sent by him. And तत्र भवत्या च अंगारवत्या प्रेषितार्या वसुन्धरा नाम वासवदत्ता धात्री च प्रतिहारम् उपस्थिताविति सन्धिः। तत्र सर्वत्र रैभ्यस गोत्र काञ्चुकीया, who has been sent by Mahasena of Ujjaini, and also तथा एवमेव तत्र भवत्या लेडीशिप् अंगारवती। अंगारवती एषा वासवदत्तायाः माता। तया प्रेषिता आर्या वसुन्धरा नाम वासवदत्ता धात्री। धात्री इत्युक्ते उपमाता, या तस्याः पोषणं कृतवती। नर्स् आर् नौ इट् केन् बि नानी। अंगारवती वासवदत्तायाः धात्रीं प्रेषितवती अत्र उदयनस्य समीपम्। एवमेव महासेनः काञ्चुकीयं प्रेषितवान् अस्ति। द्वावपि वसुन्धरा नाम प्रेषित आर्या वसुन्धरा, सा वयसि ज्येष्ठा, अतः आर्या इति अस्ति। वासवदत्ता धात्री च प्रतिहारम् उपस्थितौ इति। सः प्रतिहारिणीं वदति, विजयां निवेदयति, अस्तु गच्छ, भवती गत्वा उदयनम् एतत् सन्देशं प्रेषय यत् महासेन सकाशात्, महासेनः काञ्चुकीयं प्रेषितवान् अस्ति। एवमेव अंगारवती देवी, अंगारवती अपि वासवदत्तायाः धात्रीं प्रेषितवान् अस्ति। उभावपि
तत्र प्रवेशद्वारे भवतः प्रतीक्षां कुरुतः इति गत्वा निवेदय इति वदति। तदा एषा प्रतिहारी वदति, आर्या अदेशकालः प्रतिहारस्य। अदेशकालः इत्युक्ते इदानीं वक्तुं देशः इत्युक्ते किं स्थलं, कालः इत्युक्ते समयः। दिस् इस् नाट् द प्रापर् टैम् आर् प्लेस् फार् द मेसेज्। तत्र स्थलमपि तथा इत्युक्ते इदानीं राजा यत्र अस्ति तत्र प्रतिहारी प्रवेशः प्रायः निषिद्धः। अनन्तरम् अग्रे वदति किमर्थमिति। एषा तु केवलं तथा वदति, अदेशकालः, स्थलमपि उचितं योग्यं नास्ति, समयः अपि योग्यः नास्ति। एवं प्रतिहारस्य इत्युक्ते मया गन्तुं तत्र प्रवेशः निषिद्धः इति एव वक्तुं शक्यते। कञ्चुकीयः पृच्छति, कथम् अदेशकालो नाम इत्युक्ते कथम् इत्युक्ते किमर्थं तथा वदति, एवं सूक्तसमयः नास्ति इति। तदा सा वदति, शृणोतु आर्यः, शृणोतु आर्यः, सन्धिः अस्ति। अद्य भर्तुः सूर्यामुखप्रासादगतेन केनापि वीणा वादिता, तां च श्रुत्वा भर्त्रा भणितम्, घोषवत्याः शब्द इव श्रूयते इति। अस्तु तत्रैव। अद्य शृणोतु आर्यः, सा वदति, अस्तु किम् अभवत् इति शृणोतु। अद्य सः इदानीं राजप्रासादे अस्ति। भर्तुः सूर्यामुखप्रासाद, सूर्यामुखप्रासाद कुत्रचित् पाठान्तरे सुयामुना इत्यपि अस्ति। सूर्यामुखप्रासाद मे बी द ईस्टर्न् पैलेस् वेर् इट् वास् फेसिंग द सन्रैस्। तत्र सूर्यामुखप्रासादगतेन यदा सः तत्र तस्मिन् भवने सः गच्छन् आसीत्, तदा केनापि वीणा वादिता। somebody was playing the lute or वीणा। कोऽपि तत्र वीणावादनं करोति स्म। यदा राजा तस्मिन् मार्गे गच्छति स्म, सूर्यामुखप्रासाद दिशि गच्छति स्म, तदा सः वीणावादनं श्रुतवान्। तां च श्रुत्वा, वीणां श्रुत्वा, भर्त्रा भणितम्, भर्त्रा उक्तम्, एतत् सर्वं शी इस् रिपोर्टिङ्ग्, वाट् एवर् हेपन्ड्, एषा एवम् अभवत् इति वदन्ती अस्ति। भर्त्रा भणितं, महाराजेन भणितं, घोषवत्याः शब्द इव श्रूयते इति। घोषवती तस्य उदयनस्य अत्यन्तप्रियवीणा, या वासवदत्ता तथा उदयनयोः मध्ये सेतुः इव। दट् घोषवती वास् that was the primary like one mediator between Udayana and Vasavadatta, or who made them, who was the cause for their reunion. घोषवत्याः शब्द इव श्रूयते इति। यदा सः वीणावादन ध्वनिं श्रुतवान्, झटिति तस्य मनसि, ओ एतस्याः ध्वनिः मम घोषवत्याः इव अस्ति इति सः उक्तवान्। एतत् शक्यते वा इति प्रायः मनसि संशयः भवति। शक्यते, निश्चयेन शक्यते। यतः इदानीं बालाः पश्यन्तु, पितुः कार्यानस्य, वयं मार्गे बहु यानानि गच्छन्ति, तस्य गमनशब्दं शृणुमः, किन्तु बालाः एव इत्युक्ते ज्येष्ठानां विषये किं वदामि, किन्तु ते अत्यन्त तीक्ष्णमतयः भवन्ति। यदा पितुः कार्यानम् आगच्छति, झटिति ते वदन्ति पिता आगतः इति। अथवा कदाचित् प्राणिनामपि तथैव भवति, तेषामपि अत्यन्त ते सूक्ष्मग्राहिणः। एवम् एषः तु घोषवतीं बहु वर्षाणि वादितवान्। अतः तस्य किं वदामः, he knew the pulse of that घोषवती। प्रायः ये वादनं कुर्वन्ति, वाद्यं वादयन्ति, तेषां प्रायः एतस्याः अनुभवः स्यात्।
वैयक्तिकवाद्यानां नादः कथं भवति अस्माकं तु अस्माकं by just by the style we can make out that it is this person, that person. We cannot maybe that also those who are very experts in that can do that. अस्तु किमपि भवतु अत्र उदयनस्य वीणावादनं श्रुत्वा सः शब्दः घोषवत्याः एव इति मनसि अभासत। तथा काञ्चुकीः पृच्छति ततस्ततः अनन्तरं किम् अभवत् इति पृच्छति। पुनः उदयनस्य सन्तापः एकैक there is a saying all roads lead to Rome इति। तस्य मनसि तु अहोरात्रि अहर्निशं वासवदत्ता ध्यानमेव। अतः यत्किमपि वस्तु वा भवतु, ध्वनिः वा भवतु, रूपसादृश्यं वा भवतु, तस्य मनः पुनः तत्रैव गच्छति। ततस्ततः इति काञ्चुकीः किम् अभवत् इति तस्यापि कुतूहलः। प्रतिहारी वदति ततस्तत्र गत्वा पृष्टः कुतोऽस्या वीणाया आगम इति। प्रथमं पूर्णं पठामि अनन्तरम् अर्थं वदामि। तेन भणितम् अस्माभिर्नर्मदातीरे कूर्चगुल्मलग्ना दृष्टा यदि प्रयोजनमनया उपनीयतां भर्त्रे इति। तां चोपनीताम् अङ्के कृत्वा मोहं गतो भर्ता। ततो मोहप्रत्यागतेन बाष्पर्याकुलेन मुखेन भर्त्रा भणितं दृष्टासि घोषवती सा खलु न दृश्यत इति। आर्य ईदृशो अनवसरः कथं निवेदयामि। सा स्वस्याः कष्टं निवेदयति। प्रतिहारी किम् अभवत् एतत् नाटके यदा भवति किञ्चित् भवता एतत् दृश्यं कथं ते एवं रागेण एवम् अभवत् अनन्तरम् एवम् अभवत् एवम् अस्ति इति सा एतत् सर्वं वदति। ततः तत्र गत्वा पृष्टः आल् दीस् आर् इन् कर्मणि प्रयोग कर्मणि कदाचित् भावे अपि। ततः तत्र महाराजेन अथवा उदयनेन पृष्टः सः वादकः पृष्टः कुतः अस्याः वीणायाः आगमः इति। सः पृच्छति कुतः इत्युक्ते कस्मात् कथं भवतः हस्ते एषा वीणा अस्ति इति। अस्याः वीणायाः how is it possible that you are holding this veena or how come this veena is in your hand tatapi bhavati. Kutaha is from where, but the meaning is like he is surprised as to how this person is holding that veena. Tena bhanitam यः वीणावादनं करोति स्म सः पुरुषः उक्तवान् अस्माभिः नर्मदातीरे कूर्चगुल्मलग्ना दृष्टा। सः वदति अस्माभिः इत्युक्ते प्रायः सः अन्ये अपि तत्र नर्मदातीरे गतवन्तः। तैः कूर्चगुल्मलग्ना, कूर्चगुल्म इत्युक्ते thick bush, thicket on the banks of Narmada river. Gulma Lagna Drashta. This was caught between those the reeds and on the shores. You might have seen that like bush-like growth. तदा अन्यदपि वदति सः यदि प्रयोजनम् अनया वीणया यदि भवतः किमपि प्रयोजनमस्ति उपनीयतां भर्त्रे इति। अस्माभिः तु तत्र कुत्रचित् नदीतीरे एषा वीणा दृष्टा। तन्मध्ये बहु तत्र दर्भा इस् अ टैप् आफ् ग्रास् तृण वन्यतृणः तन्मध्ये एषा वीणा दृष्टा। अस्माकं तु किमपि तादृशप्रयोजनं नास्ति। यदि प्रयोजनम् अनया यदि भवतः एतया बहु प्रयोजनमस्ति उपनीयताम् इत्युक्ते स्वीक्रियताम् इति वदति सः।
अनन्तरम् उदयनः तां वीणां स्वीकरोति, तां च उपनीताम् इत्युक्ते राजभवनम्, उपनीता इत्युक्ते राजभवनम् आनीतवान्, अङ्के कृत्वा यथा वीणावादकाः भवन्ति तथा उत्सङ्गे he kept that veena on his lap, and then moham gatah bharta, he swooned away, he fainted, सः मूर्छितः जातः, दुःखातिशयेन सः मूर्छितः। ततो मोहप्रत्यागतेन पुनः सः यदा किञ्चित् जागृतः अभवत्, मोहप्रत्यागतेन मूर्छया यदा पुनः निवृत्तः, बाष्पपर्याकुलेन मुखेन, तस्य अत्यन्तरोदनात् मुखं सर्वं बाष्पाक्रान्तम् आसीत्। तादृशेन मुखेन भर्त्रा भणितम्, उदयनेन भणितम्, भणितम् इत्युक्ते उक्तं घोषवतीम् उद्दिश्य, दृष्टा घोषवती, सः घोषवतीम् उद्दिश्य घोषवत्या सह सम्भाषणं करोति। सा खलु न दृश्यत, दृष्टासि घोषवती, हैव सीन यू ओ घोषवती, भवती तु मया दृष्टा, सा खलु न दृश्यत इति। I have seen you, but I have not seen her. पुनः तस्य वीणाम् उद्दिश्य स्वस्य मनो वेदनां पुनः कथयति। इत्युक्ते घोषवती अत्र इदानीं तु प्राप्ता अस्ति, भवती तु पुनः प्राप्ता, नष्टा आसीत् सापि। अत्र कथा सरित्सागरे कुत्रचित् प्रायः this incident comes when again it's an assumption, not exactly these things, wherever it is not important, Father does not give any details about that. Whatever we can assume, probably while they were eloping to Vatsadesha and that Bhadravati elephant, they had to pass through the forest. For main this thing was to escape from Ujjaini and to reach Vatsadesha. Otherwise the soldiers will catch them. That was the that had happened. Moreover, and this Veena might have been dropped at that on that occasion, and later, as Udayana was completely engrossed in engrossed in Vasavadatta's love, maybe he had forgotten for some time this Ghoshavati. Though Ghoshavati was instrumental in binding them together, this is all assumption I'm telling. How Ghoshavati disappeared from the scene, how it reappeared, for that I'm giving all this. अतः प्रायः तथा अभवत्। एषः सर्वं विस्मृतवान् अनन्तरम् इदानीं घोषवती तु दृष्टा, ताम् उद्दिश्य एव सम्बोधन, दृष्टा, त्वं दृष्टासि, हे घोषवती, त्वं मया दृष्टा असि, I have seen you, you have been spotted by me. सा खलु न दृश्यता, सा वासवदत्ता या आवयोः मध्ये या इदानीं नास्ति मया सह, सा भवती तु प्राप्ता, पुनः भवत्याः प्राप्तिः भवत्, किन्तु वासवदत्तायाः न इति पुनः विलपति। आर्या ईदृशः अनवसरः, विजया वदति, आर्या इत्युक्ते पूज्या इति, महोदया, ईदृशः अनवसरः, अवसरः इत्युक्ते प्रापर् टैम् आर् चान्स्, अनवसरः, दिस् इस् नाट् द प्रापर् टैम्, कथं निवेदयामि, एवम् अस्ति। पुनः अस्माकं महाराजः यद्यपि राज्यं पुनः प्राप्तवान्, तथापि घोषवतीं प्राप्य पुनः दुःखितः जातः अस्ति, तं कथं वा निवेदयामि इति पृच्छति सा। तदा काञ्चकीयः वदति, भवती निवेद्यताम्, इदमपि तदाश्रयमेव। तदा काञ्चकीयः वदति, हे विजये, भवती इत्युक्ते हे भवती, निवेद्यताम्, अस्तु गत्वा उदयनाय निवेदयतु, यतः इदमपि तदाश्रयमेव, अस्माकम् आगमनं यदस्ति एतदपि
वासवदत्ता सम्बद्धम् एव इति। इत्युक्ते अत्र किमपि दुःखस्य वर्धनकारणं नास्ति, गत्वा विश्वासेन कथय, यतः वासवदत्ता घोषवती सम्बद्धम् अथवा वासवदत्ता सम्बन्धितविषयः एव। आर्या इयं निवेदयामि। इयम् इत्युक्ते आत्मानं निर्दिश्य इयं निवेदयामि। एष भर्ता सूर्यामुखप्रासादात् अवतरति। तदा एव सः सूर्यामुखप्रासादात् अवतरति। प्रायः सः प्रथम अट्टे सः आसीत् दुःखितः, इदानीं पुनः अवतरति, अतः तदिहैव निवेदयिष्यामि। एषा वदति किमपि योग्य स्थलस्य सः कुत्रचित् दूरे अस्ति, यदा समीपम् आगच्छति तं भवतोः आगमनं निवेदयामि इति सा वदति। भवति तथा। इदानीं रङ्गात् निष्क्रमणं भवति। काञ्चुकीयः अपि गच्छति। वसुन्धरायाः अस्मिन् दृश्ये सा न आगच्छति, अग्रे आगच्छति। अनन्तरम् उभौ निष्क्रान्तौ तत्र मिश्रविष्कम्भकः समाप्तः। ततः प्रविशति राजा विदूषकश्च. You have observed, whenever the king enters, it starts with a shloka, and that too remembering Vasavadatta. Throughout this Nataka, Maharajasya यदा यदा प्रवेशः भवति तदा सः किमपि विलपन् श्लोकम् उक्त्वा एव आगच्छति, वदति। तथा कदाचित् भवतां मनसि उदयनस्य वासवदत्ता विषये किम् ईदृशी प्रीतिः भवति वा इति. Probably, first of all, there is no negative character in this natakam. You might have observed no lady, what is it called, villain, what is the female feminine, astu lady villain ityeva vadami. तथा नास्ति. पद्मावती यद्यपि सा द्वितीया पत्नी, सापि अत्यन्त सुशीला, सद्गुणसम्पन्ना. वासवदत्तायाः विषये तु किं वक्तव्यम्. अन्ये सर्वे ये अत्र आगच्छन्ति, अस्मिन् नाटके यानि पात्राणि सन्ति सर्वाणि अत्यन्त सुसंस्कृतपात्राणि एव. Maybe it was a fact, like it has become like this, that if we see goodness, too much of goodness, we feel like suspecting some foul play or something. How can people behave like this? Because we are not used to that. One is that, or maybe he wanted to give a very good picture of all this that can exist. Looking at this drama, people can learn to be like this, or it was a fact. बहु कारणानि सन्ति. किन्तु अस्मिन् नाटके तु स्वप्नवासवदत्तनाटके आमूलाग्रम् आन्त्यम् आरम्भतः समाप्तिपर्यन्तं सर्वाणि पात्राणि उत्तमानि एव. तत्र किमपि तथा केवलं दुःखमेव, तस्य विरहदुःखमेव अन्तस्यूततया सूत्रमिव, that will be followed from first act till end. किन्तु मनुष्यस्वभावं यदा पश्यामः, तथा पद्मावत्याः मनसि ईर्ष्या अथवा वासवदत्तायाः पद्मावती विषये तथापि नास्ति. यद्यपि सा चिन्तयति मनसि, तस्याः बहु दुःखं भवति यदा पद्मावत्याः विवाहः एव सम्पन्नः इति सा जानाति. किन्तु सा किं करोति, स्वस्य भाग्यं दूषयति. अहो अकरुणाः ईश्वरः, उदयनं न दूषयति, नैव पद्मावती. बहुधा पद्मावत्याः श्लाघा प्रशंसामेव करोति. एवम् अस्मिन् नाटके पात्राणि सर्वाणि उत्तमानि एव, प्रायः उत्तमानि एव आसन्.
अथवा उत्तमसन्देशं सः प्रापयितुम् इच्छति. This is all because it is a drama and we are analyzing Bhasa's drama. कदाचित् भवति कोऽपि मन्थरा अथवा कोऽपि शकुनिः आगच्छति, किञ्चित् he gives a twist to that story. अत्र तथा किमपि नास्ति, तथापि कथायां रोचकता अस्ति. प्रायः भवन्तः अपि मया सह किम् एतम् अभिप्रायम् अङ्गीकुर्युः. Without any such this thing, many times we feel to become a thriller, there should be some sudden entry of a villain or some character, negative character. तत्र तथा किञ्चिदपि नास्ति. तथापि नाटकं प्रति अङ्कं किं भवति, किं भविष्यति अग्रिम अङ्के इति कुतूहलं तत्तु अस्ति एव. अस्तु, इदानीं राजा प्रविशति. विदूषकः अपि सर्वदा तस्य सः मर्मसचिवः तेन सहैव भवति. सः वदति, श्रुतिसुखनिनदे कथं नु देव्या स्तनयुगले जघनस्थले च सुप्ता विहगगणरजो विकीर्णदण्डा प्रतिभयमध्युषितास्यरण्यवासम्. पुनः पठामि. श्रुतिसुखनिनदे कथं नु देव्याः स्तनयुगले जघनस्थले च सुप्ता विहगगणरजो विकीर्णदण्डा प्रतिभयमध्युषितास्यरण्यवासम्. श्रुतिसुख यत्र सन्धिः अस्ति केवलं तत्र वदामि. विहगगणरजो एकपदमेव. प्रतिभयम् अध्युषिता असि अरण्यवासम्. सः वीणाम् उद्दिश्य वदति. वीणा तु निर्जीव वस्तु. ताम् उद्दिश्य किम् एषः मूर्खः वा? तत्र कालिदासः तत्र मेघम् उद्दिश्य मेघदूते खण्डकाव्य where the whole kavya is about the yaksha addressing the cloud. There he mentions when mind is not in its usual state, even inanimate becomes animate. This happens with everybody, or sometimes with pet animals. People, we have seen them pouring out their sorrow, or when they are happy they go and hug those pets, or it can be a stuffed this thing. These are all very, very natural things. The mind fails to analyze whether the person, or it can be to the mirror, or it can be to a wall. So many examples can be given, but still this happens when the mind is not in its usual state. अत्र एषः तु किञ्चित् उन्मत्तः एव, वासवदत्ताविषये उन्मत्तः. अतः अनन्तरं तस्य किमपि यत् सम्बन्धः एव नास्ति तम् उद्दिश्य न वदति. घोषवती तु दट् एव्री मोमेण्ट् वेन् Udayana thinks of Vasavadatta, the scene comes to his mind where she used to come to learn Veena. This happens very naturally. That has been brought here. Shruti Sukhaninade Katham nu Devyaha. Pratamam Anglabhashayartham vadami. Shruti Sukhaninade Saha Tamuddishya vadati. Oh sweet toned lute, you did Tasyaha, you did once rested on the chest and on the lap of the queen Vasavadatta. How did you support the terrible sojourn in the jungle, whose flights where flights of birds scattered your body with dirt? Idanim Ghoshawati katham asti. Ghoshawati is not in its usual and the way usually when instruments are played, they protect it with lot of care. They, if it is especially when it's a stringed instrument
and for the weather and all, it has to be covered and kept. Even this percussion instrument, the moment they're playing is over, immediately they cover that and keep. So as they are as and they're prone to this climatic changes, the Shruti becomes down, or so many reasons are there. So lot of care will be taken. So this Goshavati is not in its original state. That has been maybe tattered, somewhere broken. The strings might have, there are only 2, 3 strings remaining. So totally it has lost its old beauty. So he's addressing her. Shruti Sukha Ninade. सा कथमस्ति प्रथमम् अन्वयं वदामि. हे श्रुतिसुखनिनदे देव्याः स्तनयुगले जघनस्थले च सुप्ता आसीत् अथवा आसीत् भवती आसीत्. कथं नु विहग गणरजो विकीर्णदण्डा प्रतिभयम् अरण्यवासम् अध्युषिता असि. श्रुति सुख निनदे. श्रुति यस्याः वीणावादनं कर्णामृतम् आसीत्. श्रुतिसुखम् अत्यन्त सुखं ददाति स्म. निनाद इत्युक्ते स्वरः, तस्य नादः. श्रुतिसुखनिनदे, कर्णयोः अत्यन्त हर्षकरी या आसीत्. देव्याः वासवदत्तायाः स्तनयुगले जगनस्थले च. स्तनयुगले तस्याः वक्षस्थले जगनस्थले. This jagana has been misunderstood to be the back part of the body, but jagana is the below the navel, that lower part. So maybe this lute was played placing it vertically. So this usually on the lap and like this. It touches and that will be kept like that. Sukta ityukte, he is telling that action as you are happily sleeping on the lap and resting on the chest of Vasavadatta. That means you are very happy there. It was soft as she was Sukumari. All this he is telling. And such a lute, विहग गण रजो विहग गण विहगाः इत्युक्ते पक्षिणः, विहग गण इत्युक्ते पक्षिसमूहः. तेषां रजो विकीर्ण दण्ड is the long part that has been रजो विकीर्ण. That means तेषां पक्षिसमूहस्य या अत्यंत स्नेहपूर्णं वासवदत्तायाः कोमल अंगेषु लालिता अथवा शयनसुखम् अनुभूतवती. इदानीं दुर्दैववशात् पक्षिगण मलदूषितं, the droppings of the, it is in the forest. She was lying somewhere on the banks of the river near the forest. अरण्यवासं प्रतिभयम् इत्युक्ते अत्यंत भयानक स्थितिम् इदानीं द्रष्टुमेव न शक्नोमि भवतीम्. अरण्यवासम् अध्युषिता. तत्र कुत्रापि निर्जनप्रदेशे एवं किमपि उपचारं विना, किमपि भवत्याः लालनपालनं किमपि नास्ति. तादृश कठिनपरिस्थितौ इदानीं सम्पूर्णतया धूल्या आवृतासि. कथं वा भवत्याः एतादृशी स्थितिः अभवत् इति वदति सः. एषा पुष्पिताग्रा इति. इट्स् वेरी रेर् दिस् थिङ्ग्. नाट् many not very frequently found छन्दस्. 12-13 तथा भवति. तत्र प्रथमपादे 12, द्वितीयपादे 13 अक्षराणि. तद् प्रायः भासः एव प्रथमतया एतं वृत्तं तत्र प्रयुक्तवान्. पुनरेकवारं तस्य तात्पर्यम् एवमेव. पूर्वं वासवदत्तायाः कोमल ललिताङ्गेषु या लालिता अथवा शयनसुखम् अनुभूतवती,
इदानीं निर्जनप्रदेशे वने वसन्ति, तत्र पक्षिगणैः मलैः अनन्तरम् अत्यन्त प्रदूषिता ते एवं भिन्नभिन्नकारणैः प्रदूषिता कथं वा एवं तत्र आसीत् भवति इति पृच्छति। अपि च अस्निग्धासि घोषवती या तपस्विन्या न स्मरसे। पुनः प्रथमं तस्याः रूपविषये स्वरूपविषये वदति, एवं धूल्या आवृता अस्ति इति। अनन्तरम् अस्निग्धासि घोषवती, तां निन्दति घोषवतीं। किञ्चिदपि प्रीतिः एव नास्ति भवत्याः वासवदत्ता विषये। या तपस्विन्या न स्मरसि। सा कथम् आसीत् सा वासवदत्ता? तपस्विन्या अत्र ताम् उद्दिश्य एव वदति, यतः अत्यन्त श्रेष्ठ नारी सा, तां न स्मरसि त्वम्, अतः कथम् एवं कठोरहृदया जाता इति वदति। स्थगयामः वा? अस्तु, पुनः तस्य विलापः एव भवति। अस्तु, किञ्चिदत्र स्थगयामः। वसुन्धरा इस् वासवदत्ता's nurse धात्री इत्युक्ते who took care of Vasavadatta, maybe since childhood, usually like Manthara to Kaikeyi. These royal people, they appoint somebody to look after their children. Tadrishi Vasavadatta. She has been sent to the court of Udayana by Angaravati, Vasavadatta's mother. Sharada. नमस्ते भगिनी। नमस्ते। राजा उदयनः वीणावादनं श्रुत्वा he himself went to that fellow, or he sent his pretty dasi or saki tasya समीपे? भवती कथम् इच्छति भगिनी? अस्तु, न यतः अत्र यदुक्तमस्ति तद् अहं वदामि, अन्यद् मध्ये यदस्ति गेप् तत् वयमेव अस्माकं कल्पनानुगुणं कथं भवती इच्छति इति वदतु। Because of anxiety, Raja might have gone there by himself. I thought like possible. Or else, being a Raja, he might have sent his fellow, his friend, or if you want to bring too much of bhavativrata, you can tell, because Udayana is in such a desperate state. The moment he hears, he might have rushed himself. But that possibility is also there. As you said, he is a king. He must have sent, who is there? Go and get that person. Tatapi shakyam. Tatapi sambhavah अस्ति. न अतः भासस्य अत्र उद्देशः, यत्र कथायाः मुख्य इदानीं तस्य लक्ष्यं किं? पुनः वासवदत्ता उदयनेन सह तयोः समागमः। अतः एतन्मध्ये यानि पात्राणि भवन्ति तस्य विषये अधिकं न वदति। अतः अस्माभिः एव तद्विषये एवं स्यात् perhaps एवं I'm asking, it is not crystal clear in that poem. It was not given. No, it is not. Even in this thing, it has a purpose, because everything need not be told, isn't it? That can be, that is left to our imagination. There are last Mishrama, some bird is last in Vishkambaka. What is it? Is interlude. See, between two interlude means between two acts. Like so, you know, see Udayana's war, that is not told here. Then the audience or spectators will have a doubt. What happened in between, isn't it? So there should be some connecting thing. The story should have some connectivity. So the war has happened. Udayana has won the war. He has come back to Vatsadesha. All this through these characters that is told.
So usually in all the dramas, the reasons are so many characters are required, isn't it? For to enact a war, so much of that props and all we require. So there were so many limitations. Because of that, some scenes were banned, death or this war or something like that. Even eating of the bhojana drishyam, that sarvam, th- that became a practice. Nishidha. Maybe there are so many reasons for that. When a drama means they were moving from one place to another, they had to carry so many things with them, and there to live in some place. They wanted a place to reside. So number was limited, so that some scenes were to be Uh, told this through the entire characters. today's entire story was in Vatsa Udayana's Rajya only. Yes, yes. Okay. They came back from Padmavati's Rajyam. Must have come back. That is what. Whatever all of you want, you can imagine. अस्तु कः धन्यवादः भगिनी. किशोर आचार्य. Yes, my question is about that Bishkambhak. Does this mean they're playing some music during that time where they're moving things in the stage, or is it? Music definitely will be there. I told they will be seated in the front of the stage. That as a very mild, this thing will be played continuously. But now this Mishra Vishkambhaka, the characters appear on the stage. Kanchukiya and this Pratihari. Not the main characters. Sometimes it can be two chetis speaking over the past events, or Vidushaka and somebody. Any this thing possibility. So those are the two characters. Kanchukiya and that lady who guards the door. And see, look at the beauty of this thing. Guarding the door means that person should be very strong also. So women were also they were like bodybuilders, guards. Security guard means she must be a bold and well built lady. स्त्रीणां तथा नास्ति इति अस्माकं नाटकेषु एव पश्यामः. एवं एषा एव एतदेव साक्षी. प्रश्नः अस्ति पृच्छामि. कामार्ता हि प्रकृतिकृपणा चेतना चेतनेषु. स एव कालिदासस्य वाक्यम्. वासवदत्ता came back to Vatsadesha with Padmavati. Nobody in the Antapura recognized her. Good question. See, you are so attentive and listening, and you get all these questions. Here, this Vasavadatta has been in complete care of Padmavati. Though she is a person, this is all again. I'm just because you asked, I'm telling. I have not read or not. I was not prepared for this question. What I'm thinking is this Nyasa Rakshanam is a very, very big responsibility. Whether it is a thing, that then it is different. Even then they safeguard that. Now it is a person. Maybe Padmavati has come to Vatsadesha along with her attendants. Usually this Rajakumaris, suddenly when she, as she enters Vatsadesha, she will not be attended by the new servants, attendants. From her mother's house, from her kingdom, she would have brought all those
attendants, and not many. That this time gap is not long. It maybe few, you can say a few days or few months. So it's possible that Padmavati has not disclosed this to anybody, and all those who know Padmavati, all those who know Vasavada earlier, this Makarika, Padminika, or whoever it is, they have also come with her. So naturally, there is no possibility of anybody noticing her. So that is also there. मम तु एषः मनसि न आगतः एव एषः प्रश्नः. राम महादेवन महोदय. Mahodaya, I wonder where Vatsarajya was located, because now it appears from this sixth anka that Vatsarajya was on the banks of Narmada and Ujjaini was on the banks of Kshipra. And today, this Maheshwar, there is a city which previously was called Maheshmati, which is on the Maheshmati is banks of Magadha. That is Bihar. No, it is not in Bihar. Maheshmati is in Madhya Pradesh only. Maheshmati, I'm talking about Maheshwar. Magadha. Is it not? What is his name? Jarasandha. No, Magadha is different. Magadha is Bihar, isn't it? Yeah, that is Magadha is in Bihar. But I am saying that Srivatsa Desha must be probably Maheshwar of today, which is not very far from Ujjaini. It's only about less than 100 miles. Maybe And that this is on between. Narmada. This is on Narmada, bank of Narmada. But that is Ujjaini is on Kshipra. And the difference between the two is of the order of 100 kilometers, 100 miles only. Now, even now that Maheshmati is the place where Narmada goes, and there's a big palace there where Gwalior Queen was there, you remember? Ahalya Bai. Her fort is there. Holkar, Indore, Madhya Pradesh. Indore, near Indore. So I assume, I'm just making a guess, that probably Udayana was ruling in Maheshwar, and Ujjaini, that is where Vasudetta came from, was on the shores of Kshipra. Just a guess. Yes. Now, many times, this, like even when you read Ramayana, the historical, this thing, in the map, where they fall, that's a very interesting this thing. How, like, and the distance, how they tread that path, all that is interesting. Purnima Bhagini. नमो नमः महोदय. बाष्पपर्याकुलेन इत्युक्ते tears. Baष्पपर्याकुल इत्युक्ते he has cried a lot, so his face is all very it's wet with tears. तदिहैव Tat iha eva. Here itself. Tat iha eva. And the last shloka I didn't understand. That Vihaga Gana Rajo Vikirna Danda. Vihaga Gana is a group of birds. As that Ghoshavati, that Veena was lying somewhere in the reeds and the grass or thicket bushes, birds will be flying, the droppings will fall on the Veena, and even dust, water, everything would have spoiled that Veena. Vihaga Gana is Vihagaha ityukte Pakshinaha. Vihaga Gana tesham samuhaha. Rajo Vikirna Danda. Danda is the long part of that lute. With that, you have been completely smeared with dust. Understood. Clear. धन्यवादः महोदय. Jairam Mahoday. Namaste Acharya. Mama Sabdah Shruyate. श्रूयते. मम व्याकरणविषये एकः लघु प्रश्नः अस्ति. कस्मिन् विषये? व्याकरणविषये.
अद्यतन कक्षायाः अन्तिमवाक्यम् एवमस्ति या तपस्विन्या न स्मरसि इति, किन्तु या तपस्विन्या न स्मर्यते इति वक्तव्यं खलु? तत्र अत्रापि एवम् अस्ति। पूर्वमपि तद्विषये अहं न उक्तवती। एकं तृतीया अनन्तरं तथा कदाचित् भासस्य नाटकेषु अपाणिनीयप्रयोगाः दृश्यन्ते। एवं वा? सन्ति तादृश एकः कः सः वाग्व्यवहारादर्श इति सत्यव्रतशास्त्रिणः. सत्यव्रतशास्त्री is the only one ज्ञानपीठ awardee in संस्कृत. चारुदेवशास्त्री इति सः अपि अत्यन्तप्रसिद्धः वैयाकरणः. तस्य सत्यव्रतशास्त्रिणः पिता एषः चारुदेवशास्त्री. He has written many books. Among them one is वाग्व्यवहारादर्श. There he has listed out the Apaniya Prayogas of even the so-called great points. He has not left even Kalidasa. That means sometimes without any intention or some maybe a subtle this thing, some grammatical errors do happen, and it can be in Chandas also. Sometimes Chando Bhangaha Bhavati. Normally they follow. Here and there are possibilities. अस्मिन् अङ्केपि उदयनाय निवेद्यताम् इत्यस्ति खलु? उदयनः निवेद्यताम् इत्येव भवेत्। तत् शक्यते, यतः तस्मै निवेदय इति भवति व्याकरण तन्मध्ये। तं निवेदय, निवेद्यताम्, एकत्र निवेद्यताम् इति अस्ति। उदयनः निवेद्यताम् इत्येव शुद्धम् इति मन्ये पाणिनीयविषये। उदयनः निवेद्यताम्, उदयनाय निवेदय, तथा। उदयनाय निवेदय। अस्मिन् उदयनाय निवेद, अस्मिन् अङ्के उदयनाय निवेद्यताम् अस्ति खलु? एवं वा? पश्यामि एकक्षणम्। आरम्भे खलु उदयनाय कार्यं निवेद्यताम् इत्यपि वक्तुं शक्यते तत्र। निवेद्यतां वत्सराज्यलाभप्रवृद्ध उदयनाय उदयनाय। अत्र किं भवति? निवेद्यताम् इत्युक्ते तद् भिन्नं भवति। should be told that like a proclamation, a घोषणा। तथा कस्मै इति प्रश्नः यदा भवति उदयनाय इति, there it is not, it doesn't look like any dosha. That means nivedyatam he is that virukti tells that immediately you go into that hari, that tvaram sucheti. So there you can just break that sentence and then kasmai kaha nivedyatam kasmai iti bhavati. Kasmai nivedyatam. To whom should it be? Yataha निवेद्यताम् प्रायः भवति अथवा अति एवं पश्यामः चेत् अत्र दोषं न पश्यामि। तथा अस्तु, किञ्चित् तद्विषये पृच्छामि, वैयाकरण विदुषां सकाशे पृच्छामि। अथवा यद्यपि दोषः अस्ति तदपि कदाचित् दोषाय न परिकल्पते, यतः महाकविनः तत्र भासस्य तु अपाणिनीयप्रयोगाः, भरतस्यापि ये नियमाः उक्ताः तत् विरुद्ध्य कांश्चन एवं सन्ति। आचार्य अत्र तु शुद्धः एव अध्यापकाय पद्यं निवेद्यताम् इति, तत्र पद्यम् इति अत्र न उक्तं,
किं निवेदितम् इति न उक्तं, किन्तु अध्यापकाय निवेदिताम् अथवा कस्मै निवेदिताम् इत्येव तदेव, that is the beauty of karmani prayoga. Without sometimes Mentioning. without the subject or object, sometimes the intended this thing can be told. Tadapi asti. अस्तु, अन्यः कोऽपि अस्ति वा? विश्वेश्वरमहोदयस्य एवमेव अस्ति इति मन्ये, अतः न पृच्छामि। अस्तु, अत्र समापयामः। कः प्रश्नः? चोपानीतम्, अच्छा, उपनीतम्. Ch is the word, it's a sandhi. Upanitam is brought to his palace, brought back. Upa ityukte samipye iti, that was that Goshavati was brought back. That's all. Astu, samapayamah. Sarve bhavantu sukhinah, sarve santu niramayaha, sarve bhadrani pashyantu, ma kaschid dukkha bhag bhavet. ओम शांति शांति शांति। धन्यवादाः। शुभरात्रिः। परश्वः 6:30 पुनर्मिलामः।